ચાલો ચાલો સૈયરનો સાથ વૃંદાવન જઈએ રે. ચાલો ચાલો સૈયરનો સાથ વૃંદાવન જઈએ રે. સખી છે લચબીલાને સંગ હળી મળી ગાઈએ રે. સખી છે લચબીલાને સંગ હળી મળી ગાઈએ રે. વાલો જુએ છે આપણી વાટ ઊભા છે વનમાં રે. વાલો જુએ છે આપણી વાટ ઊભા છે વનમાં રે. સખી આપણા સાથ એકાંત મળ્યાનું છે મનમાં રે. સખી આપણે સાથ એકાંત મળ્યાનો છે મનમાં રે. વાલે મુરલી લીધી છે હાથ વજાડે છે કેરી રે. વાલે મુરલી લીધી છે હાથ વજાડે છે કેરી રે. એ આવી ઉભા છે જમુનાને તીર પીતાંબર પહેરી રે. આવી ઊભા છે જમુનાને તીર પીતાંબર પહેરી રે. ચાલો ચાલો સૈયરનો સાથ વૃંદાવન જઈએ રે. ચાલો ચાલો સૈયરનો સાથ વૃંદાવન જઈએ રે. સખી છે લચબીલાને સંગ હળી મળી ગાઈએ રે. સખી છે લચબીલાને સંગ હળી મળી ગાઈએ રે. વાલે પહેર્યા છે ફૂલડાના मे प्राप्यो पम स्वाहा ओम ह्रम ह्रम ओम श्रीं दं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं रं रं भगवते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ओम नं मे ब्रह्म युं ओम स्वाहा ओम ह्रम ह्रम ओम श्रीं डं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं रं रं भगवते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्री सहजानन्द परमात्मने नमः ओम मे ब्रह्म युं ओम स्वाहा ओम ह्रं ह्रं ओम श्रीं दं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं रं रं भगवते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्री सहजानन्द परमात्मने नमः ओम नं मे ब्रह्म युं ओम स्वाहा ओम ह्रम ह्रम ओम श्रीं डं ह्रीं भद्रे भद्रे देवानामं भूते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्री सहजानन्द परमात्मने नमः ओम मे ब्रह्म युं ओम स्वाहा ओम ह्रं ह्रं ओम श्रीं दं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं रं रं भगवते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्री सहजानन्द परमात्मने नमः ओम मे ब्रह्म युं ओम स्वाहा ओम ह्रं ह्रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं रं रं भगवते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्री सहजानन्द परमात्मने नमः ओम मे ब्रह्म युं ओम स्वाहा ओम ह्रं ह्रं ओम श्री सहजानन्द परमात्मने नमः ओम मे ब्रह्म युं ओम स्वाहा ओम ह्रं ह्रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं रं रं भगवते ग्लं महस्तयोगसिद्धिं मां प्रदात्रे श्री सहजानन्द परमात्मने नमः ओम मे ब्रह्म युं ओम स्वाहा ओम ह्रं ह्रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानामं भूते द्वीपे ह्रीं सं कं त्रिं योगमेवात्मानं
राम राम भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम रं मे रं यं ओम स्वाहा ओम रं रं ओम जं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम डं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम डं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं ओम श्रीं डं ह्रीं भद्रे भद्रे देवानां ओम भूते द्वीपे ह्रीं सं त्रिं योगपीवात्मानं रं रं भगवते ब्रह्महस्तयोग सिद्धिं मां प्रदात्रे श्री सहजानंद परमात्मने नमः ओम ठं मे रं यं ओम स्वाहा ओम रं रं ओम श्रीं डं ह्रीं भद्रे भद्रे છપૈયા કે નિવાસી નમો વાર વાર નમો વાર વાર આયો શરણ બિહારી શ્રીજી તાર તાર તો છપૈયા કે નિવાસી નમો વાર વાર નમો
આજે આવ્યો આનંદ આવ્યો મંગળો રે અધે અધે મળો મોટો સત્સંગ રંગે રંગાળી મતે મતે નાણ દેવા સાચા સંત મળ્યા જેથી પ્રગટ પ્રમાણ પ્રભુજી દયા ચિત્તના પાસા પુનીત ચિત્ત દિયા ચોટ સરી સરી નિષ્કુળાનંદ કિરીટ પ્રીત મારી દેશુ થઈ ચિત્ત મારે જગમાય સહાય શ્રી હરિએ કરી કરી કૃપા તે કહી નવ જાય વીરો નવરાજ પરે પરે નોએ ત્રસ ગર્ભવાસ દસ જાણિયાની દયા દયા સિંધુ આપે અવિનાશ દસ પાસ વાસે રહ્યા રહ્યા નહીં સંશય કોઈ શોક પ્રગટ પ્રભુને પામી પામી વૃત્તિ આનંદ અલોક કહો કઈ રહી ખામી ખામી ગમીને થાય છે થાટ સુખ મુખે નાવે કયું કયું નિષ્કુળાનંદ તે માટ કાજ આજ શરણ સોરાયની જય ગોપીનાથજી મહારાજની શામળાજી ભગવાનની જય Jai